कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः कमलासनपानिना ललाटे लिखिताम् अक्षरपङ्क्तिम् अस्य जन्तोः परिमार्जय मातः अङ्घ्रिनाथे धनिकद्वारनिवासदुःखदोक्तम् वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्दुराननं तिक्कस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गिं प्रातर्नमामि जगतां जननीम् अशेषलोकादिनाथगृहिणीम् अमृताप्तिपुत्रिम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालाम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुहोर्विदधती वदने मुरारेः प्रेमत्रपा प्रनिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिश दुसागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मैक्षणमीक्षणार्धम् आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालि ललितोरसिकैटबारेः धारादरे स्फुरति या तटिदङ्गने वा मातुः समस्त जगतां महनीयमूर्तिः भद्राणि मे दिशदु भार्गवनन्दनायाः बाह्वान्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः प्राप्तं पदं प्रथमतः खलु यत्र भावात् माङ्गल्यबाजिमधुमादिनिमन्मधेन मया पदेत्तदिह मन्दरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दत्या दयानुपवनो द्रविणाम्बुदाराम् अस्मिन्न किञ्चन विहङ्गशिशो विशन्ने दुष्कर्म चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयात्रा दृष्टा स्थिविष्टपपदं सुलभं भजन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं मम पुष्करविष्टरायाः गीतेवतेति करुडत्वज सुन्दरीति शाकाम्बरीति शशिशेखरवल्लभेति सृष्टिस्तुतिप्रलय केलिशसंस्थितायै तस्यै नमः त्रिभुवनेकगुरोस्तु रन्यैः श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्नवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिबाणनायै नमोस्तु दुग्धोततिजन्मभूम्यै नालीक नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीटिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु, नमोस्तु देवादिदयापरायै नमोस्तु शाज्ञायुधवल्लभायै नमोस्तु देवे भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु, दामो नमोस्तु कान्ते कमले नमोस्तु नमोऽस्तु भूत्यै नमोस्तु देवादिभिरक्षितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये यत्कटाक्षसमुपासना विधिःसेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरिं भजे सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसीद मह्यं दिग्गस्थिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजला प्लुताङ्गिं प्रातर्नवामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीम् <tongue> तिद् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः कमलासनपानिना ललाटे लिखिताम् अक्षरपङ्क्तिं मस्य जन्तोः परिमार्जय मातः अङ्घ्रिनाथे धनिकद्वारनिवासदुःखदोक्तम् वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्दुराननं तिक्कस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलालुताङ्गिं प्रातर्नमामि जगतां जननीम् अशेषलोकादिनाथगृहिणीम् अमृताप्तिपुत्रीम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालाम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुहोर्विदधती वदने मुरारेः प्रेमत्रपा प्रनिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिश दुसागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मैक्षणमीक्षणार्धम् इन्दिवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालि ललितोरसिकैटबारेः धारादरे स्फुरति या तटिदङ्गने वा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशदु भार्गवनन्दनायाः बाह्वान्तरे मुरचितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला का कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्र भावात् माङ्गल्यबाजिमधुमादिनिमन्मधेन मया पतेत्तदिह मन्दरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दत्या दयानुपवनो द्रविणाम्बुदाराम् अस्मिन्न किञ्चन विहङ्गशिशो विशन्ने दुष्कर्म दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टा विशिष्टमतयोऽपि यया दयात्रा दृष्टा सिविष्टपपदं सुलभं भजन्ते दृष्टिप्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं मम पुष्करविष्टरायाः गीतेवदेति करुडत्वज सुन्दरीति शाकाम्बरीति शशिशेखरवल्लभेति सृष्टिस्तुतिप्रलय केलिशसंस्थितायै तस्यै नमः त्रिभुवनेकगुरोस्तु रन्यैः श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्नवायै शक्त्यै नमोस्तु, नमोस्तु, नमोस्तु शतपत्रनिकेतनायै तुष्टे नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिबाणनायै नमोऽस्तु दुग्धोततिजन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीटिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शाज्ञायुधवल्लभायै नमोस्तु देवे भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरक्षितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये यत्कटाक्षसमुपासनविधिस्सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरिं भजे सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसीद मह्यं दिग्गस्थिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाङ्गिं प्रातर्नमामि जगतां जननी अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः कमलासनपानिनाललाटे लिखिताम् अक्षरपङ्क्तिम् अस्य जन्तोः परिमार्जय मातः अङ्घ्रिनाथे धनिकद्वारनिवासदुःखदोक्त्रीम् वन्दे वन्दारुमन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्दुराननं तिक्कस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृताप्तिपुत्रिम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालाम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता वदने मुरारेः प्रेमत्रपा प्रनिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिश दुसागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मैक्षणमीक्षणार्धम् इन्दिवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालि ललितोरसिकैटबारेः धारादरे स्फुरति या तटिदङ्गने वा मातुः जगतां महनीयमूर्तिः भद्राणि मे दिशदु भार्गवनन्दनायाः बाह्वान्तरे हा। मुरजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला का कल्याणमावहतु मे कमलालयाः प्राप्तं पदं प्रथमतः खलु यत्र भावात् माङ्गल्यबाजिमधुमादिनिमन्मधेन पतेत्तदिह मन्दरमीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दत्या दयानुपवनो द्रविणाम्बुदाराम् अस्मिन्न किञ्चन विहङ्गशिशो विशन्ने दुष्कर्म दुष्कर्मघर्ममपनीयचिराय दूरं नारायणप्रणयिनी इष्टा विशिष्ट यया दयात्रा दृष्टा सिविष्टपपदं सुलभं भजन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं मम पुष्करविष्टरायाः वतेति करुडत्वज सुन्दरीति शाकाम्बरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलय संस्थितायै तस्यै नमः त्रिभुवनैकगुरोस्तु रन्यैः श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्नवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टे नमोस्तु नमोस्तु नालीक पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिबाणनायै नमोऽस्तु दुग्धोततिजन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीटिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापराय नमोस्तु शाज्ञायुधवल्लभायै नमोस्तु देवे भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमले नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरक्षितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्ये यत्कटाक्षसमुपासनविधिसेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरिं भजे सरसिजनयने सरोजहस्ते धवलतरान् शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूति करिप्रसीद मह्यं दिग्गस्थिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गिं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीम्